नमो नमः। षष्ठकक्ष्यायाः रुचिरा इति पाठ्यपुस्तकस्य अनुशिक्षणे स्वागतम्। अद्य वयम् अहः आह च इति चतुर्दशपाठस्य अभ्यासभागं पठामः। प्रथमः अभ्यासः अधोलिखितानां पदानां समुचितान् अर्थान् मेलयत। अत्र अभ्यासे क तथा ख इति भागद्वयम् अस्ति। क भागे यानि पदानि सन्ति तेषां समानार्थकपदानि ख भागे सन्ति। सम्यक् अर्थं ज्ञात्वा तेषां मेलनं कुर्मः। क भागस्य प्रथमः शब्दः कः अस्ति? हस्ते इति अस्ति। हस्ते इति हस्तशब्दस्य सप्तमी एकवचनरूपम् अस्ति। अस्य समानार्थकं शब्दं ख भागे पश्यतु। अस्य समानार्थकः शब्दः करे इति अस्ति। अतः एतयोः मेलनं करोतु। क भागे अपरः शब्दः कः अस्ति? सद्यः अस्ति। सद्यः इति शब्दस्य अर्थं जानन्ति वा? अस्य अर्थः अस्ति झटिति। सद्यः इति शब्दस्य समानार्थकः शब्दः ख भागे कः अस्ति? शीघ्रम् अस्ति। क भागे सहसा इति पदम् अस्ति। अस्य हिंदी भाषायाम् अर्थः अस्ति अचानक इति। ख भागे अस्य समानार्थकं पश्यन्तु। तत्र अकस्मात् इति समानार्थकपदम् अस्ति। धनम् इति नपुंसकलिङ्गपदम् अस्ति। धनम् इत्यस्य समानार्थकं शब्दं ख भागे अन्विषन्तु। अस्य समानार्थकः शब्दः अस्ति द्रविणम् इति। क भागे आकाशम् इति पदं पश्यन्तु। अस्य समानार्थकः शब्दः ख भागे कः अस्ति? आकाशम् इति शब्दस्य समानार्थकः शब्दः गगनम् इति अस्ति। धरा इत्यस्य समानार्थकः शब्दः अस्ति पृथ्वी इति। धराम् इति द्वितीया विभक्ति एकवचनरूपम्। अतः पृथ्वीम् इत्यपि द्वितीया विभक्तिरूपम्। समानार्थकः शब्दः अस्ति पृथ्वीम् इति। द्वितीयः अभ्यासः मञ्जूषातः उचितं विलोमपदं चित्वा लिखत। विलोमपदम् अर्थात् विरुद्धर्थकं पदम्। मञ्जूषां पश्यन्तु। तत्र प्रविशति, सेवकः, मूर्खः, नेतुं, नीचैः, दुःखितः इति पदानि सन्ति। अभ्यासं पश्यन्तु। क भागे चतुरः इति पदम् अस्ति। अस्य अर्थं जानन्ति वा? अस्य अर्थः अस्ति बुद्धिमान्। यस्य बुद्धिः न भवति सः कः? सः मूर्खः। ख भागं पश्यन्तु। तत्र किं पदम् अस्ति? आनेतुं पदम् अस्ति। आनेतुम् इति पदे आ तथा नेतुम् इति पदद्वयम् अस्ति। अस्य विपरीतार्थकपदं वदन्तु। अस्य विपरीतार्थकपदम् अस्ति नेतुम्। ग भागं पश्यन्तु। अत्र निर्गच्छति इति पदम् अस्ति। अस्य अर्थं पाठभागे पठितवन्तः। वदन्ति वा? अस्य अर्थः बहिः गच्छति अस्ति। मञ्जूषां पश्यन्तु। अस्य विलोमपदं किम् अस्ति? अस्य विलोमपदम् अस्ति प्रविशति इति। घ भागं पश्यन्तु। घ भागे किं पदम् अस्ति? तत्र स्वामी इति पदम् अस्ति। अस्य विलोमपदं मञ्जूषायां किम् अस्ति? सेवकः अस्ति। ङ भागं पठन्तु। ङ भागे प्रसन्नः इति पदम् अस्ति। अस्य विलोमपदं मञ्जूषायां किम् अस्ति? मञ्जूषायां दुःखितः इति पदं प्रसन्नस्य विलोमार्थे अस्ति। च भागे अपरं किं पदम् अस्ति? तत्र उच्चैः इति पदम् अस्ति। अधुना मञ्जूषायाम् अवशिष्टं पदं किम् अस्ति? नीचैः अस्ति। तत् एव अस्य विपरीतपदम् अस्ति। अग्रिमम् अभ्यासं पठामः। तृतीयः अभ्यासः मञ्जूषातः उचितम् अव्ययपदं चित्वा रिक्तस्थानानि पूरयत। प्रथमं मञ्जूषां पश्यन्तु। मञ्जूषायाम् इव, अपि, एव, च, उच्चैः इति पदानि सन्ति। एतानि सर्वाणि अव्ययपदानि सन्ति। वाक्यस्य अर्थं ज्ञात्वा यत् पदं यत्र उचितं भवति तत्
तत्रैव योजयामः। क भागस्य प्रश्नं पश्यन्तु। बालकाः बालिकाः क्रीडाक्षेत्रे क्रीडन्ति। अत्र किम् अव्ययम् उचितम् अस्ति? च इति पदम् उचितम् अस्ति। च इति अव्ययपदम् अस्ति। अस्य आङ्ग्लभाषायाम् अर्थः एण्ड् इति अस्ति। उत्तरम् अस्ति बालकाः बालिकाः च क्रीडाक्षेत्रे क्रीडन्ति। ख भागं पश्यन्तु। तत्र मेघाः गर्जन्ति इति अस्ति। मेघाः कथं गर्जन्ति? मेघाः उच्चैः गर्जन्ति। उच्चैः अर्थात् लाउडली। उच्चैः इति अव्ययपदं गर्जनक्रियायाः विशेषणम् अस्ति। तस्मात् उच्चैः इति अव्ययपदम् उचितं भवति। तथा च पूर्णं वाक्यं भवति मेघाः उच्चैः गर्जन्ति इति। ग भागस्य प्रश्नं पश्यन्तु। तत्र किम् अस्ति? बकः हंसः श्वेतः भवति इति अस्ति। हंसः श्वेतः भवति, बकः श्वेतः भवति। बकः कः इव श्वेतः भवति? बकः हंसः इव श्वेतः भवति। इव अर्थात् जैसे। घ भागस्य वाक्यं पश्यन्तु। तत्र राष्ट्रस्य ध्येयवाक्यम् अस्ति सत्यं जयते इति। अत्र किं पदं योग्यं भवति? अत्र एव इति निश्चयार्थकम् अव्ययपदं योग्यं भवति। अतः उत्तरम् अस्ति सत्यम् एव जयते इति। ङ भागस्य वाक्यं पश्यन्तु। तत्र अहं पठामि, त्वं पठ। अधुना मञ्जूषायाम् अवशिष्टं किम् अस्ति? तत्र अपि इति पदम् अस्ति। योजयित्वा वाक्यनिर्माणं कुर्मः। अहं पठामि, त्वम् अपि पठ। अग्रिमम् अभ्यासं पश्यन्तु। चतुर्थः अभ्यासः। अधोलिखितानां प्रश्नानाम् उत्तरं लिखत। पाठस्य आधारेण प्रश्नानाम् उत्तरं लिखामः। क प्रश्नसङ्ख्यां पश्यन्तु। अजीजः गृहं गन्तुं किं वाञ्छति? पाठभागं पश्यन्तु। पाठे एषः अंशः अस्ति। एकदासः गृहं गन्तुम् अवकाशं वाञ्छति। अतः उत्तरम् अस्ति अजीजः गृहं गन्तुम् अवकाशं वाञ्छति। ख भागस्य प्रश्नं पश्यन्तु। स्वामी मूर्खः आसीत् चतुरः वा? उत्तरज्ञानाय कथां पठामः। पाठे एतत् वाक्यम् अस्ति स्वामी चतुरः आसीत्। उत्तरम् अस्ति स्वामी चतुरः आसीत्। ग भागस्य प्रश्नं पश्यन्तु। अजीजः कां व्यथां श्रावयति? पुनः पाठं पश्यन्तु। पाठे वाक्यम् अस्ति सः तां सर्वां व्यथां श्रावयति। अतः उत्तरं भवति अजीजः वृद्धां व्यथां श्रावयति। घ भागस्य प्रश्नं पठन्तु। अन्यामक्षिका कुत्र दशति? उत्तरज्ञानाय पाठं पश्यामः। पाठे एवम् अस्ति एका अन्यामक्षिका निर्गच्छति, सा ललाटे दशति। अतः उत्तरं भवति अन्यामक्षिका ललाटे दशति। अग्रिमं प्रश्नं पश्यतु। स्वामी अजीजाय किं दातुं न इच्छति? पाठे एवम् अस्ति सा विचारयति स्वामी अजीजाय धनं दातुं न इच्छति। उत्तरम् अस्ति स्वामी अजीजाय धनं दातुं न इच्छति इति। अधुना पञ्चमम् अभ्यासं पठामः। निर्देशानुसारं लकार परिवर्तनं कुरुत। अत्र कोष्ठके लकाराणां निर्देशः अस्ति। तदनुसारं लकाराणां परिवर्तनं करणीयम्। प्रथमम् उदाहरणं पश्यन्तु। अजीजः परिश्रमी आसीत्। एतत् वाक्यं लङ्लकारे अस्ति। कोष्ठके लङ्लकारं प्रति वर्तमानकालं प्रति परिवर्तनाय निर्देशः अस्ति। आसीत् इत्यस्य लट्लकारः अस्ति इति भवति। अतः वाक्यं लिखामः अजीजः परिश्रमी अस्ति। क भागं पश्यन्तु।
अहम शिक्षकाय धनं ददामि इति। अस्य कोष्ठके लृट् लकारे परिवर्तनाय निर्देशः अस्ति। ददामि इति क्रियापदं लट् लकारे अस्ति। ददामि इत्यस्य लृट् अर्थात् भविष्यत्कालः अस्ति दास्यामि इति। अतः वाक्यम् अस्ति अहं शिक्षकाय धनं दास्यामि। ख भागे वाक्यम् अस्ति परिश्रमी जनाः धनं प्राप्स्यति। कोष्ठके लट् लकारे परिवर्तनाय निर्देशः अस्ति। प्राप्स्यति इति लृट् लकारपदम् अस्ति। अस्य अर्थः अस्ति पायेगा इति। लट् लकारे प्राप्नोति इति रूपं भवति। अतः वाक्यं परिश्रमी जनाः धनं प्राप्नोति। अपरं वाक्यं पश्यन्तु। स्वामी उच्चैः वदति। एतत् लङ् लकारे परिवर्तनीयम्। वदति इति क्रियापदं कस्मिन् लकारे अस्ति? लट् लकारे अस्ति। अस्य लङ् लकार रूपम् अस्ति अवदत् इति। अतः वाक्यम् अभवत् स्वामी उच्चैः अवदत्। घ भागं पश्यन्तु। अजीजः पेटिकां गृह्णाति। कोष्ठके लृट् लकारे परिवर्तनाय निर्देशः अस्ति। गृह्णाति इति क्रियापदं लट् लकारे अस्ति। अस्य अर्थः लेता है, टेक अस्ति। अस्य लृट् लकार रूपं किम्? ग्रहीष्यति इति। उत्तरम् अजीजः पेटिकां ग्रहीष्यति। न भागं पश्यन्तु। त्वम् उच्चैः पठसि। कोष्ठके लट् लकारे परिवर्तनाय निर्देशः अस्ति। पठसि इत्यस्य लोट् लकार रूपं भवति पठ इति। उत्तरं लिखामः त्वम् उच्चैः पठ। षष्ठः अभ्यासः। अधोलिखितानि वाक्यानि घटनाक्रमानुसारं लिखता। अत्र पाठस्थाः केचन अंशाः सन्ति, परन्तु घटनाक्रमानुसारं न सन्ति। घटनाक्रमानुसारं लेखनीयम् अस्ति। तेषां क्रमः कथम् अस्ति इति पाठं दृष्ट्वा ज्ञानं कुर्मः। क भागे स्वामी अजीजाय अवकाशस्य पूर्णं धनं ददाति इति वाक्यम् अस्ति। पाठे अयम् अंशः कुत्र अस्ति? अयम् अंशः पाठस्य अन्ते अस्ति। तत् अनुसारं योजयामः। घ पाठानुसारम् एव भवति। ख भागः यत्र अजीजः सरलः परिश्रमी च आसीत् इति। तदनन्तरं घ भागः यत्र एकदासः गृहं गन्तुम् अवकाशं वाञ्छति इति। तदनन्तरं ग भागः यत्र अजीजः पेटिकाम् आनयति इति अस्ति। तदनन्तरं भवति च भागः यत्र मक्षिके स्वामिनं दशतः। अधुना वदन्तु। मक्षिके यदा दशतः तदा स्वामी किं करोति? स्वामी चीत् करोति। अतः ङ भागः अस्ति पीडितः स्वामी अत्युच्चैः चीत् करोति। अधुना जानन्ति खलु अन्तिमः कः इति? अन्तिमे क भागं योजयन्तु तथा पठन्तु। स्वामी अजीजाय अवकाशस्य पूर्णं धनं ददाति। अभ्यासभागे अर्थमेलनं, विलोमपदानां परिचयः, अव्ययपदानां प्रयोगः, पाठस्य प्रश्नोत्तराणि, लकारपरिवर्तनं, घटनानुसारं कथासंयोजनम् इति विषयाः पठिताः। अग्रिमे पाठे पुनर्मिलामः। धन्यवादः।